श्री गणेशाय नमः सर्वे ऊचुः यतोऽनन्त शक्तेरनन्ताश्च जीवा यतो निर्गुणाद प्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेद भिन्नं सदा तं गणेशं नमामो भजामः यतश्चाविरासीज्जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंघा मनुष्या सदा तं गणेशं नमामो भजामः यतो वह्नि भानु भवो भुर्जलं च यतः सागरा चंद्रमा व्योम वायुः यतस्थावरा जंगमा वृक्ष संघा सदा तं गणेशं नमामो भजामः यतो दानवा किन्नरा यक्ष संघा यतश्चारणा वारणाश्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः संपदो भक्तसंतोषिकास्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्र संपद्यतो वांछितार्थो यतो भक्त विघ्नास्तथानेकरूपः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्त शक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोका हि नाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृणन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः श्री गणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठे नरः त्रिसंध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति यो जपे दष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोष्टसिद्धिरवानप्नुयात् यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचये द्वन्द्वगतं राजवन्ध्यं न संशयः विद्याकामो लभेद् विद्यां पुत्रार्थी पुत्रमाप्नुयात् वांछितान् लभते सर्वान् नेकविंशतिवारतः यो जपेत् परया भक्त्या गजानन परो नरः एवमुक्त्वा ततो देव शान्तर्धानं गतः प्रभुः इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्।